शुक्लां भरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशं अनेकदन्तं भक्तानां एकदन्तमुपास्महे प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरिन्नित्यं मायुः कामार्थसिद्धये वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च नवमं बालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यः पठेन्नरः नच विघ्नभयं तस्य सर्वसिद्धिकरम् लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपे गणपति स्तोत्रम् षड्दिवासैः फलम् लभे संवत्सरेण सिद्धिम् च लभते नात्र संशयः प्रसादतः इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्।